पुराणानाम् आलयं करुणालयं नमामि भगवत्पादशङ्करं लोकशङ्करं। नारायणसमारम्भां व्यासशङ्करमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम्। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। सभाय नमः। वयं संस्कृतस्य अध्ययनार्थम् अत्र उपस्थिताः। किञ्चित् संस्कृतं जानीमः, किञ्चित् संस्कृतं न जानीमः। अस्माकं सर्वेषामपि किञ्चित् संस्कृतज्ञानम् अस्ति, किञ्चित् संस्कृतज्ञानं नास्ति। तथापि वयं सर्वेपि एकं तपः कर्तुम् अत्र उपस्थिताः। साधारणतया दिनत्रयं तपः भवति, अत्र सार्धदिनमेव तपः। भगवान् भगवद्गीतायाम् उक्तवान् त्रीणि कार्याणि अवश्यं कर्तव्यानि। कानि त्रीणि कार्याणि? केऽपि जानन्ति वा? भोजनं निद्रां करोतु, निद्रां कुर्मः एकं। भगवान् उक्तवान् वा? निद्रां कर्तव्यम् इति उक्तवान्, अतीव सन्तोषः। एकं कार्यं निद्रा, अन्यत् कार्यं किम्? वदन्तु भयं न करोतु। भोजनं कर्तव्यं। प्रथमकार्यं निद्रा, द्वितीयकार्यं भोजनम्, अनन्तरं किं? क्रीडा। एतत् भगवद्गीतायाम् अस्ति वा? रामायणे अस्ति वा? भारते अस्ति वा? सम्यक् उक्तवान् भवान्। अतीव मनुष्याणाम् अनुकूलं वचनम् उक्तवान्। वयं सर्वेपि मनुष्याः वा न वा? मनुष्याः वा अन्ये वा? वदन्तु, मनुष्याः वा अमनुष्याः वा? मनुष्याः एव। मनुष्यैः कार्याणि कानि त्रीणि कर्तव्यानि? निद्रा, भोजनं, क्रीडा, अनन्तरं क्रीडा। निद्रा, भोजनं, क्रीडा इति त्रीणि कार्याणि कर्तव्यानि इति कति जनानाम् अत्र विषये अङ्गीकारः अस्ति? ते हस्तम् उत्क्षिपन्तु। अस्माभिः त्रीणि कार्याणि कर्तव्यानि: निद्रा, भोजनं, क्रीडा। एतानि कर्तव्यानि इति केषाम् अभिमतमस्ति? ते हस्तम् उत्क्षिपन्तु। एकः, द्वौ, अपि च द्वौ एव। भवतां मतं बलहीनं जातम्। किन्तु यद्यपि मोदी महाशयस्य बलम् इदानीं बलहीनं जातं भारतदेशे, अतः भवतः अपि बलं न्यूनं जातम्। अतः चिन्तां न करोतु। भवान् मतं केऽपि न अङ्गीकुर्वन्ति, तथापि भवान् साधयति, प्रयत्नं करोतु। सर्वेषां निद्रा इत्युक्ते निद्रा नास्ति इति कृत्वा निद्रा आवश्यकी इति वदति। भोजनं नास्ति इति कृत्वा भोजनम् आवश्यकमिति वदति। क्रीडा नास्ति इति कृत्वा क्रीडा आवश्यकमिति वदति। एतद् अवश्यं चिन्तनीयं। मया किं चिन्तनीयं, किं वक्तव्यमिति अहं
निर्निश्चयम् आगतः। महोदयः एकं निश्चयं मम कृते दत्तवान्। अतः एतत् सत्यं विचारणीयं। मनुष्याणां निद्रा भिन्ना, मनुष्येतराणामपि निद्रा भिन्ना। मनुष्येतराः नाम पशु पक्षी कृमिकीटकाः। मनुष्येतराः तेषां निद्रा अस्ति वा? मनुष्य पशु अस्ति वा नास्ति? निद्रा अस्ति। मनुष्याणामपि निद्रा अस्ति। मनुष्याणां निद्रा अस्ति वा? नास्ति इति महोदयस्य उद्देशः। सामान्य पशु पक्षी कृमिकीटकादयः अपि निद्रां प्राप्नुवन्ति, मनुष्यः निद्रां न प्राप्नोति। कारणं किम्? सर्वदापि रात्रौ अपि 12वादनपर्यन्तम् 1वादनपर्यन्तं जागरणं करोति। अतः वयं सर्वेपि जागरणं कुर्मः, रात्रौ निद्रां न कुर्मः। अमेरिकायां रात्रौ निद्रां कुर्वन्ति, भारतदेशे जनाः रात्रौ निद्रां न कुर्वन्ति। अस्माकम् अनुभवः। भोजनं कुर्मः इति वयं चिन्तयामः। पशवः भोजनं कुर्वन्ति वा? कुर्वन्ति। समाधानम् अस्ति वा नास्ति? कुर्वन्ति। दृढसमाधानम् अस्ति वा अल्पसमाधानं? दृढं। तर्हि उच्चैर्वदन्तु। कुर्वन्ति। एवं पशुपक्षिकृमिकीटकादीनां भोजनमस्ति, मनुष्याणामपि भोजनमस्ति वा नास्ति? अस्ति। अस्ति। तेपि भोजनं कुर्वन्ति, किन्तु महोदयस्य भावः अस्ति भोजनं न कुर्मः। भोजनं न कुर्मः। निद्राम् इत्युक्ते अत्र निद्रां कुर्वन्ति, किन्तु सः भारतदेशं दृष्ट्वा भारतदेशं चिन्तयित्वा वदति निद्रां न कुर्वन्ति, निद्रा आवश्यकी। भोजनम् आवश्यकं, भोजनम् आवश्यकं, किन्तु भोजनं पाकं विना भवति वा पाकेन भोजनं भवति वा? पाकेन। पाकं कृत्वा भोजनं। किन्तु सर्वेपि क्रीतभोजनं कुर्वन्ति। क्रीतभोजनं नाम ज्ञायते? आपणे गत्वा हे प्रभो मातः भवती अन्नं ददातु, उपहारं ददातु, इड्ली ददातु, चाय ददातु इति गृहे भोजनं न कुर्वन्ति इति महोदयस्य उद्देशः। महोदयस्य उद्देशः सामान्य उद्देशः न, विशिष्टः उद्देशः। अत एव सः परिहासार्थं नोक्तवान्, गृहे भोजनं न इच्छन्ति जनाः, बहिर्भोजनम् इच्छन्ति। अतः बहिर्भोजनम् आवश्यकं, भोजनम् आवश्यकं मनुष्याणाम्। अन्यत् क्रीडा अस्ति वा? पक्षिणः पशवः क्रीडन्ति वा? क्रीडन्ति। वयमपि क्रीडामः वा? किन्तु वयं न क्रीडामः इति महोदयः वदति। क्रीडनार्थं समयः नास्ति। आचार्यशङ्कराः उक्तवन्तः बालस्तावत् क्रीडासक्तः। इदानीं बालकाः यदि संस्कृतभारतीकेन्द्रम् आगच्छन्ति क्रीडन्ति, यदि संस्कृतभारतीकेन्द्रं नास्ति, बालकानां मेलनस्थानं नास्ति, तर्हि न क्रीडन्ति। युवकाः क्रीडन्ति वा? युवकाः अपि न क्रीडन्ति एते। तरुणस्तावत् तरुणीसक्तः, किन्तु एते तु विद्यासक्ताः, बुद्धिमन्तः। अतः युवकाः अपि न क्रीडन्ति। परीक्षां करोमि, उत्तीर्णः भवामि, परीक्षां करोमि, उत्तीर्णः भवामि, धनं सम्पादयामि, उद्योगं सम्पादयामि, उद्योगं सम्पादयामि इति सर्वत्र अन्वेषणं कुर्वन्ति। किञ्चित् विनोदं कर्तुमपि समयं न प्राप्नुवन्ति इति महोदयस्य उद्देशः। वृद्धाः क्रीडन्ति वा? महोदयः अङ्गीकृतवान् तस्य पक्षं।
अतः सः एक एव क्रीडति, अन्ये केऽपि न क्रीडति। यस्य मनसि विश्रान्तिर्नास्ति तस्य क्रीडा न भवति। यस्य मनसि चिन्ताः सन्ति सः न क्रीडति। यस्य मनसि धनं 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 धनम् आवश्यकं, धनम् अर्थः आवश्यकः, धनं सम्पादनीयम् इति ये चिन्तनं कुर्वन्ति तेषामपि क्रीडनं न भवति। गच्छतु, पाठशालां गच्छतु, पठतु, गृहे किञ्चित् क्रीडन् न क्रीडतु, गच्छतु इति मातापितरः वदन्ति। बालकानामपि क्रीडा नास्ति, युवकानामपि क्रीडा नास्ति, वृद्धानामपि क्रीडा नास्ति। अतः महोदयस्य उद्देशः अस्ति क्रीडा आवश्यकी। अहं विनोदेन वदामि वा सत्यं? भवान् मनः ज्ञात्वा उक्तवान् वा, नो चेत् अन्यदेव किमपि मम मतम् अहम् उक्तवान्? जानाति वा मम भाषणं? सर्वेपि मम भाषां जानन्ति न जानन्ति? जानन्ति। एककण्ठेन जानन्ति वा भिन्नभिन्नकण्ठेन जानन्ति वा? एककण्ठेन जानन्ति इत्युक्ते अन्यः वदति इति कृत्वा अहं वदामि इत्यर्थः। वदतु इत्युक्तवान् इति कृत्वा अहं वदामि। वयं भिन्नभिन्नकण्ठेन वदामः, वयं जानीमः वा न जानीमः? अरे तथापि एककण्ठेन उक्तवन्तः। अतः सर्वेपि वयं भिन्नकण्ठाः वा एककण्ठाः वा सर्वेषामपि निद्रा नास्ति, भोजनं नास्ति, एवं क्रीडापि नास्ति। अपि च एकं वर्तते, मनुष्याणाम् अस्माकं च सहजः धर्मः किमस्ति? भयं। महोदयः नोक्तवान्, भयं नास्ति जनान्। नास्ति वा अस्ति वा? एतदस्ति इति अङ्गीकृतवान्। भोजनं नास्ति इत्युक्तवान्, निद्रा नास्ति इत्युक्तवान्, क्रीडा नास्ति इत्युक्तवान्, भयं तु अस्ति इत्युक्तवान्। किं विषये भयं? किं विषये भयं? भयमपि नास्ति। मम उद्देशेन भयं नास्ति, महोदयोद्देशेन भयमस्ति। किं भयमस्ति? पुत्रः शृणोति वा न वा? पुत्री शृणोति वा न वा? पिता शृणोति वा न वा? माता शृणोति वा न वा? अधिकारी शृणोति वा न वा? सेवकः शृणोति वा न वा? इति सर्वेषां भयम्। अतः भयम् अस्ति इति उक्तवान्। मम उद्देशेन पिता वदति इति, पिता वदति, पितुः वचनं कर्तव्यम् इति विश्वासः नास्ति। अतः पितृवचने विश्वासः नास्ति पुत्रस्य, अतः पुत्रस्य भयं नास्ति, निर्भयं। पत्युः विषयं, पत्युः वचनं पत्नी शृणुयात् इति नियमः अस्ति, किन्तु पत्युः वचनं पत्नी शृणोति वा न वा? पत्युः भयं, पत्न्याः अपि भयं। पुत्रस्य मातापित्रोः परस्परं भयं, न शृण्वन्ति, श्रवणं नास्ति। यदि भगवन्तः आचार्यशङ्कराः उक्तवन्तः, द्वितीयः भवति इति भयम्। अन्यः अस्ति इति कृत्वा भयं करोति मनुष्यः। पशुरपि तथैव। पशुरपि किं करोति? सर्वेषाम् अवगमनं भवति वा? अवगतविषयं वदामि वा अनवगतविषयं वदामि? चिन्तनीयान् विषयान् एकवारं वयं चिन्तयितुं महोदयः मम मार्गदर्शनं कृतवान्, धन्यवादः। अतः अस्माभिः एतदेव चिन्तनीयं। भयं भवति किन्तु भयं न भवति। भयनटनं भवति, निर्भयं स्थातुम् इच्छन्ति। अतः भयमपि
न वर्तते, भयं न वर्तते। ज्येष्ठः इति भयं नास्ति, कनिष्ठः इति भयं नावश्यकं, किन्तु तत्रापि भयमस्ति। अनावश्यकभयमस्ति, आवश्यकभयं नास्ति। जानन्ति वा युवकः? जानाति वा न जानाति? किञ्चित् स्तब्धः, प्रयत्नं करोति, प्रयत्नं करोति वा? इति वदतु। अतः एवं सर्वेषामपि एकविधतया भयं नास्ति, एकविधतया भयमस्ति। सर्वेषां मृत्युकारणतः भयमस्ति वा? आम्। अस्ति वा? तस्य भयं नास्ति, एवं किञ्चिदपि चलनं नास्ति। अहं किमपि न करोमि इति धैर्यं। सः पूर्वमेव नाटकं करोति इति जानाति। अतः एवं रीत्या वयं भयम् आवश्यकं भयं न कुर्मः, अनावश्यकं भयं कुर्मः। आवश्यकीं निद्रां न कुर्मः, अनावश्यकीं निद्रां स्वीकुर्मः। आवश्यकीं निद्रां न स्वीकुर्मः, अनावश्यकीं निद्रां स्वीकुर्मः। श्रमं कृत्वा निद्रा प्राप्तव्या। विना श्रमं कार्यं नास्ति इति निद्रां कुर्मः। कार्यं नास्ति, किं कुर्मः? निद्रां कुर्मः। श्रमं कृत्वा निद्रा कर्तव्या इति भारतीय संस्कारः। श्रमं कृत्वा एव। वत्से शृणोति वा? भयमस्ति वा? नास्ति, इदानीं तु नास्ति। मम तु भयमस्ति। सर्वेषाम् अवगमनं भवति वा न भवति वा इति मम भयमस्ति। अतः भारतीयजनानाम् अत्र सर्वेषामपि भारतीयजनानाम् एकं किमुक्तवान् अहं? भयं निद्रा श्रमं कृत्वा निद्रा श्रमं कृत्वा जीवनं कर्तव्यमिति भारतीयसिद्धान्तः। श्रमं कृत्वा यः निद्रां करोति सः एव निद्रां करोति। अतः इदानीं सर्वेषां निद्रा नास्ति इत्युक्ते अर्थः ज्ञातो वा महोदयस्य भावेन? श्रमं कृत्वा निद्रां न कुर्वन्ति, कार्यं नास्ति अद्य इति कृत्वा निद्रां कुर्वन्ति। ये युवकाः वा भवन्तु, वृद्धाः भवन्तु, बालाः वा भवन्तु, ये श्रमं कुर्वन्ति तेषां निद्रा भवति। ये विना श्रमं अनावश्यकं कार्यं नास्ति इति चिन्तयित्वा ये निद्रां कुर्वन्ति तेषां निद्रा। अपि च निद्रां कुर्वन्ति इत्युक्ते अत्यन्तम् अलसत्वेन निद्रां कुर्वन्ति। आलस्येन निद्रां कुर्वन्ति, किन्तु सहजनिद्रां न कुर्वन्ति। अतः सहजनिद्रा साधनं कर्तव्यम् एकं कार्यं, तत् किञ्चित् धर्मः इति उच्यते। धर्मेणैव निद्रा भवति। श्रमं कृत्वा जीवनेन निद्रां प्राप्तुं शक्नुमः। एवं रीत्या अस्माभिः चिन्तनं करणीयम्। एवं भोजनमपि, भोजनं न कुर्मः, भोगं कुर्मः। उदरपूर्णतायाम् अपि भोजनं कुर्मः। अनावश्यकभोजनं कुर्मः, आवश्यकभोजनं न कुर्मः। आवश्यकभोजनं नाम किम्? क्षुधा यदा भवति तदा एव भोजनं। क्षुधा नाम भोजन इच्छा। क्षुधा नाम भोजन इच्छा। यदा भोजनेच्छा तदा पाकं कृत्वा श्रमं प्राप्य पाकस्य फलम् अन्नं, शाकं, चोष्यं, दधि एतत् सर्वम् अन्यस्य अतिथेः कृते दत्वा
तदा अस्माभिर्भोजनं कर्तव्यम्। एतादृशं श्रमं ये केऽपि कुर्वन्ति न। दैवात् अतिथिः भवति चेत् वयम् एवं कुर्मः, किन्तु साधारणतया वयं न कुर्मः। अतः भोजनमपि सम्यक् न कुर्मः। अर्धभोजनं कृत्वा अत्र पातयामः, अर्धभोजनं कृत्वा अत्र पातयामः, अर्धभोजनं कृत्वा अत्र पातयामः, व्यर्थं कुर्मः। भोजनमित्युक्ते उपविश्य भोजनम्, आसनेन भूमौ उपविश्य भोजनं कर्तव्यं, किन्तु भूमौ उपविश्य भोजनं न कुर्मः। अतः महोदयस्य उद्देशेन भोजनं न कुर्मः इत्युक्ते उपविश्य अतिथिजनेन सह अतिथेः कृत्वा अतिथेः भोजनं दत्वा वयं भोजनं कुर्मः, अतिथिना सह भोजनं कुर्मः, तर्हि भोजनं भवति। उत्तिष्ठामि उत्तिष्ठामि वत्से, भवती पलायनं करोतु, अहम् उपविष्टवान् इति कृत्वा भवती धावनं करोतु। गच्छतु गच्छतु, कार्यमस्ति। अहम् अत्र भूमौ उपविष्टवान्, तस्याः न दृश्यते इति कृत्वा सः गच्छति। अतः भोजनविषयेपि एतादृशः अस्माकं सिद्धान्तः। निद्राविषयेपि सिद्धान्तः, श्रमं प्राप्य निद्रा कर्तव्या, विना श्रमं निद्रा सा निद्रा न भवति। आलस्येन निद्रा वा, कार्यं विना निद्रा वा, एतादृशी निद्रा न कर्तव्या। अपि च भोजनं, क्रीडा एव नास्ति, एका एव क्रीडा एतत्। सर्वेषां क्रीडा, हस्तः न चलति, पादः न चलति, दृष्टिरपि न चलति, तादृशी क्रीडा कथं क्रीडा? अतः क्रीडा अपि क्रीडा नास्ति। क्रीडा इति अत्र क्रीडामः, पार्श्वे बालकः अस्ति तर्हि तेन सह वयं न क्रीडामः। बन्धवः गृहे आगच्छन्ति, मिलन्ति, मेलनानन्तरं पुनः मम चलवाण्याम् अहमत्र उपविशामि, तस्य चलवाण्यां सः तत्र उपविशति, अन्यः सर्वेपि बन्धवः मिलिताः। मेलनानन्तरं भवत्याः कृते किञ्चित् साहाय्यं करोमि पाके इति चिन्तनं नास्ति। भवतः कृते किञ्चित् कार्ये साहाय्यं करोमि वा, चिन्ता नास्ति। कार्यं नास्ति, किमपि नास्ति, सर्वेषां सङ्गणकमेव कार्यं, सङ्गणकमेव कार्यं, शरीरश्रमकरं कार्यं न वर्तते। अतः शरीरश्रमकरं कार्यं नास्ति, सङ्गणक उपविश्य कार्यम्। उपवेशने कष्टं, पादयोः पीडा भवति। अहम् आसनेव उपविशामि, आसनेव भोजनम्, आसनेव निद्रा, आसनेव। एतयोः एवं कर्तुं न शक्नुमः। वैद्यः उक्तवान्, एवं न करोतु इति उक्तवान्, पादाभ्यामेव गच्छतु इति उक्तवान्। एते महोदयाः सर्वेपि उक्तवन्तः, महोदय आतपः अस्ति, बहु आतपः अस्ति, भवान् पादरक्षां धारयतु इति महोदयः पादरक्षां दत्तवान् मम कृते। अल्पाल्पश्रममपि न सहामहे। अतः लोके एषः अभ्यासः जातः। अतः श्रमं विना जीवनाभ्यासः जातः, श्रमं विना भोजनाभ्यासः। अत एव निद्रा नास्ति, क्रीडापि नास्ति, विनोदः नास्ति, परस्परं भाषणं नास्ति। यदि भाषणं शृणोति वा, अवगच्छति वा, नाटकं करोति वा? तत्र बालकाः शृण्वन्ति वा, किञ्चित् प्रयत्नं कुर्वन्ति वा, सम्यक् अस्ति वा, मुखप्रीत्या वदन्ति वा, मुखप्रीत्या वदन्ति वा, अवगत्य वदन्ति वा, अवगत्य वदन्ति वा, अनवगत्य वदन्ति वा, अवगत्य वदन्ति वा, भवान् वदति वा? वदामः। अतः एवं वयं सर्वेपि एवं क्रीडां कुर्मः, भयं कुर्मः।
सर्वदापि जीवनं नास्ति जीवनं नास्ति जीवनं नास्ति इत्येव भवति। जीवनमस्ति तथापि जीवनं नास्ति। मम जीवनमस्ति मम पुत्रस्य जीवनं नास्ति इति भयं। मम पुत्रस्य जीवनमस्ति मम पौत्रस्य जीवनं नास्ति। मम ऐश्वर्यं पर्याप्तं न भवति। मम ऐश्वर्यम् इतोपि आवश्यकम्। एकं गृहमस्ति पर्याप्तं नास्ति, द्वितीयं गृहम् आवश्यकम्। अमेरिकायां तु बहु विशालगृहाणि दृष्टवान्, बहु विशालगृहाणि, किन्तु तत्र लिङ्ग् लिट् द्वौ स्तः। पुत्राः अन्यत्र उद्योगार्थं गतः, अन्यः अपि तत्र अन्यत्र गतः। भारतदेशे 10 जनाः मिलित्वा अपि इदानीं भारतदेशेपि सन्तानः नास्ति। जनानां भारतदेशे अपि जनानां ज्ञायते वा? इत्युक्ते ज्ञायते इत्यर्थः वा न ज्ञायते इत्यर्थः? वाचा वर्तते संस्कृतभारत्यां, वाचा वर्तते। ज्ञायते वा न ज्ञायते वा? किञ्चित् ज्ञायते, सम्यक् उक्तवान्। अतः एवं केवलम् अङ्गीकारो वा नाङ्गीकारो वा न ज्ञायते वा? ज्ञायते वा न ज्ञायते वा? सर्वस्यापि एकमेव समाधानम्। अतः वाचा भाषणं नास्ति, मौनम् अमेरिका स्थानं, बहु शान्तस्थानं। तपस्विनां योगं योगभूमिः एषा। बहु आनन्दः भवति, तपः करणार्थम् आनन्दः भवति। तत्र बालकाः कोलाहलं कुर्वन्ति, हे कोलाहलं न करोतु न करोतु इति वयमपि वदामः, यतः अभ्यासः। अत्र निश्शब्दवातावरणं, निर्ध्वनिवाहनचालनं, वाहनचालनमपि निर्ध्वनि, ध्वनिरहितमेव भवति। एवं सर्वत्रापि निर्ध्वनिवातावरणं, निश्शब्दं गमनं, निश्शब्दं गृहे आगमनं, केवलम् अमायकतया पतिः पत्नी एकवारं कुशलं वा कुशलं। यतः पत्नी अपि कार्यालयं गत्वा आगच्छति, पतिः अपि कार्यालयं गत्वा आगच्छति, किञ्चित् समयः न लभ्यते, तत्रापि मौनं। कुत्र वयं भाषणं कुर्मः? अतः सर्वत्रापि एतस्य सर्वस्यापि कारणं किमित्युक्ते नित्यचिन्ता, नित्यभयं, नित्यविरागः। शास्त्रीयविरागः न, नित्यविरागः, नित्य अधैर्यं, नित्य असम्बन्धः, सम्बन्धः नास्ति केनापि सह कस्यापि। अतः एतादृशं वातावरणं वयं दृष्ट्वा ज्ञातवन्तः, श्रुत्वा ज्ञातवन्तः, वयम् अस्माकं कर्तव्यं किमिति न ज्ञातवन्तः। अतः वदति शास्त्रम्, आलोचयतु, आलोचनं कृत्वा एव कार्यं करोतु, कार्यं कृत्वा एव अस्माभिः बलं सम्पादनीयं, बलं सम्पादयतु, सन्तानं सम्पादयतु। विशेषेण एतद्विषयमपि अहं वदामि, पुरुषाणां बालकानां वा स्त्रीणां वा बालिकानां 25 वर्षाभ्यन्तरे विवाहः कर्तव्यः, किन्तु वयं नेच्छामः। पुत्रः उद्योगं प्राप्नोतु, धर्मः, पुत्री उद्योगं प्राप्नोतु, धर्मः, स्नुषा उद्योगं प्राप्नोतु, धर्मः, उद्योगे अनुभवः प्राप्तव्यः। 40 वर्षपर्यन्तं विवाहः न भवति। कदा विवाहः? कदा विवाहः? विवाहः कदा कर्तव्यः? वत्से विवाहं करोति वा? न? भवान् विवाहं करोति वा वत्स? न? एवं धर्मस्य स्थानं यदस्ति, विवाहेन धर्मस्य स्थानं। किन्तु संस्कृतभारत्यां वयमपि कार्यं करोतु इति वदामः, धर्मं न वदामः। विवाहः भवेदिति कः वदति? पाठशालायां विवाहः भवतु इति वदति वा?
मोहः अस्ति तर्हि स्वयं विवाहं कुर्वन्ति, किन्तु धर्मेण विवाहम् इति न चिन्तयन्ति। अधर्मेण विवाह एव विवाहः। अतः धर्मः कुत्र गतः? अत एव मनुष्याणां युवकानां युवतीनामपि निद्रा नास्ति, बालकानां बालिकानामपि निद्रा नास्ति, आहारं नास्ति, आहारः नास्ति, एवं यत्किञ्चिदपि क्रीडापि नास्ति, निरन्तरं चिन्ता चिन्ता चिन्ता। विवेकानन्दः यदा आगतवान् तदानीं जनानां सर्वेषामपि आहारः आसीत्। केषाञ्चन भारतीयजनानाम् आहारः नासीत्, किन्तु अमेरिकाजनानां बहु भोजनमासीत्, बहु सम्पत्तिः आसीत्। कारणं तदानीं प्रारम्भः अभवत्। पुत्राणां वा मातापितॄणां वा स्वातन्त्र्यप्रारम्भः अभवत्। पुत्रेण सह मम सम्बन्धो नास्ति। तत्पूर्वं विवेकानन्दस्य आगमनात् पूर्वं सर्वेपि विश्वे सर्वत्र एकमेव धर्मवर्तनं कृतवन्तः। केचन गोल्ड् स्मितः आसन्। गोल्ड् स्मितः इत्युक्ते सुवर्ण आभरण निर्माण वंशपारंपर्य धर्मः आसीत् अमेरिकायां। कश्चित् अयः किं वदन्ति, अयः ऐरन् स्मित् अपि भवति स्म पूर्वकाले आसीत्। इदानीं तदानीं यदा विवेकानन्दः आगतः तदानीम् ऐरन् स्मिताः अपि न सन्ति, गोल्ड् स्मिताः। स्मिताः इत्युक्ते सुवर्णमस्ति इति सन्तोषप्रकटनं। स्मित् शब्दः अन्यार्थे नास्ति। स्मितं यत्र भवति स्वकर्मेण स्वकर्मणा तम् अभ्यर्च्य सिद्धिं विन्दति मानवः, भगवद्गीतायाम् अस्ति। स्वे स्वे कर्मण्यभिरतः संसिद्धिं लभते नरः, स्वकर्मणा तम् अभ्यर्च्य सिद्धिं विन्दति मानवः। मम कर्म किं, मया किं कर्तव्यमिति आलोचनं न कुर्वन्ति, मया किं न कर्तव्यमिति आलोचयन्ति। विवेकानन्दः यदा आसीत्, यदा आगतः चिकागो नगरं, श्रीकगो नगरं तत्पूर्वं श्रीकराः गावः बहवः तत्र आसन्। अतः चिकागो नगरं न, श्रीकगो नगरं तत्। सम्पद्युक्त गावः तत्र सञ्चारं कुर्वन्ति स्म। नव्यार्कः न, न्यूयार्क् न, नव्यार्कः, नौवर्क् न, नवार्कः, आस्थिन् न, आस्थिन्, आस्था वर्तते जनानाम्। अपि च आस्थिन् नगर पार्श्वे किं नगरमस्ति? डालस् न, दलाल नगर। दलैः अलम्, दलं नाम पुष्पं विकसति, विकसनेन दलानि पृथक् पृथक् भवन्ति। पृथक् पृथक् आलोचनैः अलम् वयम् एकभूताः आलोचनं कुर्मः इति दलालनगरं सृष्टम्। दलैः भेदैः अलम्। एतत् कपिलारण्यं वा कालिफोर्निया वा? कपिलारण्यं। कपिलारण्यम् इति वयं प्रचारं न कुर्मः तर्हि कथं भवति कपिलारण्यम्? एतत् स्थानं किम्? एतस्य स्थानस्य नाम अन्नपूर्णम्। आना नाम अन्नं, हकारं पकारम् उच्चारन्ति कर्णाटकजनाः, हालु इति कुर्वन्ति। अतः कर्णाटकजनाः प्रथमम् आगत्य अत्र आना हैन् इति उक्तवन्तः। अन्नं पूर्णम्, अन्नं है इत्यपि हिन्दीमपि योजयित्वा उक्तवन्तः। अतः अन्नस्य स्थानम् एतत्। एवमेव अत्र सन्त् वर्तते, सन्
सन् इति वदन्ति सन्त जनानां कृते सन् इति पदप्रयोगः सन् पुत्रः भवति सन् सूर्यः भवति सन् सज्जनः अपि भवति सन् दियागो सन् द्वियाजी सः यागद्वयं कृतवान् पूर्वं सर्वमपि एवम् आसीत् द्वियाजी महाशयः भवान् यागद्वयं कृतवान् भवतः धन्यवादः इत्येवं सन् दियागो इति कृतवन्तः शान्ता आना अन्नादेवी शान्ता सा स्त्री कार्यसाधिका एवं अत्र आङ्ग्लपदानां नूतन पदानि संस्कृतपदानि स्रष्टुं संस्कृतभारतीम् आगताः वयं केवलं भाषायाः शिक्षणार्थं नागताः धर्मस्य शिक्षणार्थम् आगताः वयम् अतः धर्मस्य शिक्षणं कर्तुमेव भाषा भाषायाः शिक्षणं व्यवहारार्थं न मम भावः आङ्ग्लभाषायाम् अहं वदामि मम भावं भवतः कोऽपि क्लेशः वा एषः अमायकः रब्धः भवत्याः कोऽपि क्लेशः वा अहम् आङ्ग्लभाषायां वदामि संस्कृते वदामि वा किमर्थं संस्कृतेन मधुरमस्ति वा किं आङ्ग्लभाषायां माधुर्यं नास्ति वा गृहे सर्वमपि संस्कृतमयं कृतवती वा अतीव सन्तोषः एवं संस्कृतेन वदतु अहं संस्कृतेन वदामि इति धैर्यवत्यः धैर्यकर्तारः पुरुषाः स्त्रियः अत्र उपस्थिताः अतः एवं धैर्यं वस्ते भवती शृणोति वा अमायकचलनचित्रं पश्यति वा चलनचित्रं पश्यति वा शृणोति वा शृणोति जानाति वा जानाति न जानाति वदतु धैर्येण अमेरिका जनानां बालिकानां बहु मातापितृभक्तिः अतः मौनं कुर्वन्ति मौनं न करोति वा धैर्यं न भयं न करोति अतः एवं वयं सर्वेपि धर्मार्थं प्रयत्नं कर्तुम् अत्र उपस्थिताः संस्कृतभारती अत एव आहार निद्रा भय मैथुनानि सामान्यमेतत् पशुभिर्नराणां धर्मो हि तेषाम् अधिको विशेषः धर्मेण हीनाः पशुभिः समानाः इति अस्माकं पूर्वजाः एकं सुभाषितम् उक्तवन्तः आहारः निद्रा भयम् एवं क्रीडा तत् क्रीडा एव सन्तान उत्पत्तेः कारणम् अतः एवं एतानि कार्याणि पशवः अपि कुर्वन्ति मनुष्याः अपि कुर्वन्ति तर्हि मनुष्याणां विकासः न भवति देवीं वाचमजनयन्त देवाः तां विश्वरूपाः पशवो वदन्ति सा नो मन्द्राक्षमूर्च्छं दुहाना धेनुर्वागस्मानुपसुष्टुतैतु इति एकं मन्त्रं वयं शृणुमः देवीं वाचम् उपास्महे वाचं देवीम् उपास्महे अत्र वर्तते उपविष्टा सरस्वती गायत्री एव सा एव सरस्वती सा एव सावित्री एवं भिन्न भिन्न रूपा तस्याः पुरतः उपविश्य वयं साधनं कर्तुम् आगताः प्रातः तदेव वयं चिन्तितवन्तः एष समयः एकवारं स्मरणमस्ति वा वदन्तु भोजन साधनार्थः वदतु उच्चैः वदतु वच्चे समयसाधनार्थं सार्थकं क्रियतां पुनर्लभ्य सदवकाशः वृथा न क्रियताम् उच्चैः वदन्तु एष समयः साधनार्थः सार्थकः क्रियताम्
पुनरलभ्यः सदवकाशः वृथा न क्रियताम् वृथा न क्रियताम् वृथा न क्रियताम् वृथा न क्रियताम्। अतः धर्मस्य साधनार्थं भारतीय संस्कृतेः स्थापनार्थं वयम् आगताः इति आलोचनं कुर्मः तर्हि प्रतिदिनम् अस्माकं कार्यमेव कार्यं भवति। मम गृहे संस्कृतिः भवेत्, मम गृहे धर्मः भवेत्, मम भाषा अपि धार्मिकी भाषा सांस्कृतिकी भाषा भवेत्, लौकिकी व्यावहारिकी भाषा सर्वत्रापि भवति। इदानीं 50 वर्षाणि जातानि, 60 वर्षाणि जातानि, 70 वर्षाणि जातानि, किमहं कर्तुं शक्नोमि? नीरसत्वं मास्तु। अहं बालः न जानामि इति बालेषु अनुग्रहं न कुर्वन्तु। बालः इच्छति वा न वा इति भयमपि न कुर्वन्तु। मम बालिका इच्छति वा न इच्छति वा इति भयं न प्राप्नुवन्तु। अस्माकं मार्गं वयं स्थापयामः। जीवनार्थम् आगताः इति वयं चिन्तयामः तर्हि जीवनार्थमेव प्रयत्नः भवति। वयं केऽपि जीवनार्थं नागताः। मनुष्याः जीवनार्थं न, मनुष्याः धर्मार्थम् आगताः। सर्वेपि मनुष्याः, सर्वेषामपि मनुष्याणां धर्मः मुख्यप्रयोजनं। धर्मेण हीनाः पशुभिः समानाः। अन्यदेकं सूक्तमस्ति, ज्ञानेन हीनाः पशुभिः समानाः। वयं धर्मं स्थापयामः, ज्ञानं साधयामः। धर्मं स्थापयामः, ज्ञानं साधयामः। महोदय, कष्टमस्ति वा? अवगमनमस्ति? अतः किञ्चित् अवगमनमस्ति वा? सम्यक् अवगमनमस्ति वा? सम्यक्। अतः एवं रीत्या धर्माय इति यदि वयं चिन्तयामः, धर्मः इत्युक्ते भगवत्प्रीत्यर्थम्। अतः संस्कृतभारतीकार्यक्रमः धर्मप्रीतिकरः। महोदय, समयः कियत् अस्ति? अतीतः, बहु अतीतः, बहु न, किञ्चित् समये जागरणं जातम्। नो चेत् महोदय वचनपर्यन्तमहं पूर्वमेव न। अतः एतत् कर्तव्यं, बहु साधनं कर्तव्यं। संस्कृत अध्ययनं कृत्वा वयं केवलं भारतीयाः एव पठामः। केवलं मानवजन्म इत्युक्ते केवलं भारतीयानां जन्म एव वा? अन्ये मनुष्याः न भवन्ति वा? विवेकानन्दः एकः आगत्य पाश्चात्यान् बहून् सः साधितवान्। एकः चिन्मय मिशन् संस्थाधिपः आगत्य बहून् पाश्चात्यजनान् उत्थापितवन्तः। एवं बहवः स्वामिनः इस्कान् जनाः आगत्य बहून् पाश्चात्यान् उत्थापितवन्तः, श्रीकृष्णकथा लोलान् कृतवन्तः। किन्तु इतोपि अमेरिका समाप्ता वा? इतोपि अस्ति वा अमेरिका? अतः अस्माकं गृहे गृहे वातावरणं संस्कृतम् आनेतव्यम्। तदनन्तरं वयं सर्वेपि संस्कृतवातावरणिकाः, मातृभाषा भक्ताः। गृहे सर्वैरपि मातृभाषा एव वक्तव्या। गृहे सर्वैरपि मातृभाषा एव वक्तव्या। मातृभूमेः चिन्तनं कर्तव्यं, मातृसेवा कर्तव्या। अत्र मातापितरौ द्वौ आगतौ मम परिचितौ। अतः एवं रीत्या अत्रापि बहवः सन्ति, उदाहरणार्थं वदामि। अतः एवं रीत्या मातापितरः अत्र जीवनं कर्तुम् इच्छन्ति, अत्रैव वयं तिष्ठामः इति चिन्तयन्ति। किमर्थं? केवलं जीवनार्थं वा? धर्मस्थापनार्थं, भक्तिस्थापनार्थं, धैर्यस्थापनार्थम्। अत्र सामान्य पशुवत् ये सन्ति जनाः, पशुवत् स्थितानां जनानां धर्मं वयं बोधयामः। अस्माकं सर्वेषां संस्कृतभाषणम् अस्माकं सुखार्थम् अस्माकं न, अस्माकं जीवनं सर्वदापि परार्थम्।
वयं भुक्ति भारतदेशे भुक्तिर्नास्ति इति वयं नागतवन्तः। भारतदेशे इदानीमपि बहु भुक्तिरस्ति, इदानीमपि बहु श्रमकराः जनाः न सन्ति। अत्र श्रमकराः जनाः भवन्तः संस्कृतभारती कार्यकर्तारः इत्युक्ते श्रमजीवनः। रात्रौ दिवा सर्वकाल सर्वावस्थासु कार्यं कृत्वा अलसाः न भवन्ति। इतोपि कार्यं न कृतम्, इतोपि कार्यं न कृतम् इति तपः कर्तव्यम्। भगवद्गीतायां त्रीणि कार्याणि सन्ति। निद्रा भोजनं न, यज्ञो दानं तपः। यज्ञोदानं तपश्चैव इति अहं प्रारब्धुम् ऐच्छम्। महोदयः मम प्रसादं दत्तवान्। आहारः निद्रा भयम् इति द्वयं दत्तवान्। अहमेक आहार निद्रा क्रीडा इत्युक्तवान्। चतुर्थम् अहम् उक्तवान् भयम् इति। एतत् सर्वेषां समानम्। मनुष्याणां किमित्युक्ते धर्मस्थापनं ज्ञानस्थापनं। भारतीयाः सर्वेपि एतत् कार्यं साधयितुं भारतीयग्रन्थानाम् आलोचनं कुर्युः। भारतीयग्रन्थाः एव अस्माकं प्रमाणम्। इदानीं विज्ञानशास्त्रम् अत्र वर्तते इत्युक्ते भारतीयाः जनाः संस्कारवन्तः भारतीयजनाः अमेरिका जनानाम् अमेरिका संस्थानां सेवां कुर्वन्ति इति कृत्वा अमेरिकायाः प्रकाशः जातः। वयम् अमेरिकायाः प्रकाशार्थम् आगताः। अमेरिकायां वयम् अस्माकं जीवनं सर्वम् अत्र व्यवस्थार्थं वयं समर्पणं कुर्मः। अस्माकं अमेरिकायां जीवनम् अस्माकम् उत्तम उन्नति कृते, उन्नतिः नाम का? निरन्तरश्रमकरणम् उन्नतिः। धर्मः मम कर्म अहं करोमि, मम कर्तव्यम् अहं करोमि, किन्तु भारतदेशस्य मूलतां रक्षामि, धर्मस्य मूलतां रक्षामि, ज्ञानस्य मूलतां रक्षामि, आत्मज्ञानस्य मूलतां रक्षामि। बहु ज्ञानानि सन्ति, बहु अध्येतव्यानि सन्ति। अध्ययनं कुर्मः, रात्रिन्दिवम् अध्ययनं कुर्मः, रात्रिन्दिवं कार्यं कृत्वा धनं सम्पादयामः न, रात्रिन्दिवं प्रयत्नं कृत्वा। ऋषिः कः उक्तवान्, अत्रिः कः किम् उक्तवान्? अत्र नामानि लिखितवन्तः। अत्रिः, भरद्वाजः, अपि च कः? विश्वामित्रः वा एषः? बहु कोपेन वदति विश्वामित्रः। गायत्री मन्त्रस्य उपदेष्टा सः विश्वामित्रः, सः एव इति मन्ये। अतः गायत्री मन्त्रस्य ऋषिः, गायत्र्याः गायत्री छन्दः, विश्वामित्रः ऋषिः, देवता गायत्री देवता इत्येवं मन्त्रस्य स्थापनं कृतवन्तः वयम्। अतः ऋषीणां नामानि तत्र दत्तानि। भरद्वाजमहर्षिः किं कृतवान्? विमानशास्त्रं रचितवान्। अत्रिमहर्षिः किं कृतवान्? अतः अभिमानिनः वयं भवामः। अत्रि अनुभवं, विश्वामित्र अनुभवं, योगानुभवं, सर्वसाधनानुभवं कृत्वा एष समयः साधनार्थः सार्थकः क्रियतामिति प्रातः यत् अहं वाचा उक्तवान्, गीतरूपेण उक्तवान्, तस्य क्रियार्थं वयमत्र सङ्कल्पं कृतवन्तः। वयं केवलं जीवनयात्रार्थं न गताः, अत्रैव जीवनं कुर्मः इति केवलम् अस्माकम् आशा न। अस्माकं भारतीयसंस्कृतिस्थापनं, ये भारतीयसंस्कृतिं स्थापयन्ति तान् जनान् वयम् इच्छामः। भारतीय अत एव सामवेदं षण्मुखशर्मा महोदयः आगच्छन्ति शृणुमः। केवलं श्रुत्वा त्यजामः वा? आचरणं कुर्मः वा? आचरणम् इत्युक्ते केवलं पारायणं कुर्मः, रामायणपारायणं कुर्मः वा? तदर्थं ज्ञात्वा सर्वेषां कृते वदामः वा? सर्वेषां बहु भयेन वदति, कोऽपि न शृणोति। उच्चैर्वदतु। भयं किमर्थमस्ति? विवेकानन्दस्य सोदरी सर्वेषां कृते वदतु। उत्तिष्ठतु।
अर्थं ज्ञात्वा पुरतः आगतवती खलु उपविष्टवती खलु क्रिया कर्तव्या न वा भवतीं दृष्ट्वा सर्वेपि कुर्युः न वा ते जानन्ति महोदय तर्हि वदतु जानन्ति इति वदतु अहं वदतु इति वदामि मम कृते वदतु किं वदामि महोदय किं वदामि इति न किं श्रुतवती सारांशं वदतु ओ धर्मसंस्थापनार्थं कुर्वन्तु ज्ञानम् अपि सम्पादयन्तु धैर्यं प्राप्नुवन्तु प्रथमम् अतः नायमात्मा बलहीनेन लभ्यः इति उक्तवान् विवेकानन्दः तस्य आचरणं वयं कुर्मः क्रिया भवती उत्साहिनी उत्तिष्ठतु वत्से भवत्याः अनुभवं वदतु एकनिमेषं शीघ्रं समयः अभवत् चिन्तयामि सर्वे भयविषयं न चिन्तयित्वा निद्राविषयं न चिन्तयित्वा धर्मं पाठयन्तु तदनन्तरं क्रियामाचरन्तु वचनं किमर्थमिति वदतु अनन्तरम् एकः बालकः वदतु कोऽपि आगच्छतु मम भाषणस्य सारांशं वदतु भोजनं न करणीयम् निद्रामपि न करणीयं क्रीडामपि न करणीयं वयं सर्वे इदानीं सुखेन जीवामः खलु अतः नावश्यकम् महोदयः निद्रा आवश्यकी भोजनम् आवश्यकं क्रीडा आवश्यकी इति आरम्भं कृतवान् भवान् परिश्रमं कृतवान् इत्युक्ते निद्रा किमर्थं धर्मार्थं वदतु धर्मार्थं बलात्कारेण वदतु भवतु बलात्कारेणापि भाषा बोधनीया मातृभाषा अपि मृदुवदनेन बालकः न जानाति बुद्धिर्नास्ति इत्यपि तेलुगुभाषया मातृभाषया वयं वदामः बुद्धिमान् बुद्धिमान् इति वदामः सः जानाति वा वयम् अस्माकं तेलुगुभाषां न जानाति अस्माकं हिन्दीभाषां न जानाति तिष्ठतु बलात्कारेण भवान् धर्ममिति वदतु किमपि निद्रा न कर्तव्या भोजनं न कर्तव्यम् इति कः वदति तर्हि वदतु धर्मार्थं निद्रां करोमि धर्मार्थं निद्रां प्रयत्नं करोमि धर्मार्थं तदेव भोजनं क्रीडां कर्तुं प्रयत्नं प्रयत्नं करोमि एवं धर्मार्थं क्रीडां कर्तुं धर्मार्थं क्रीडां कर्तुं क्षम्यताम् अधर्मार्थं क्रीडां कृतवन्तः पाण्डवाः कौरवाः धर्मराजः नेच्छति तथापि बलात्कारितवन्तः अतः एवं कर्तव्यमिति वयं सर्वेपि शृणुमः अतीव सन्तोषः एवं रीत्या सर्वेपि युवकाः युवत्यः अपि कार्यशूराः भवन्तु सर्वेपि आलोचयन्तु भारतीयधर्मः कः इति एवम् अनुष्ठानं किमिति जानन्तु अतः वयं सर्वेपि श्रद्धया दीक्षिताः भवामः शुभम्